तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्य भगवतो अरहतो सम्मा सम्बुद्धस्स। एवं मे सुतं एकं समयं भगवा वाराणस्यां विहरति इसिपत्ने निगदाये। तत्र को भगवा पंचवग्ये भिक्खु आमन्तेसि। द्वे मे भिक्खवे अन्तापब्जितेन न सेवितव्या योचायं कामेषु कामसुकल्लिकानुयोगो। हीनो गम्मो पोतुज्जनिको अनरियो अनर्थसंहितो। योचायं अत्थ किल मतानुयोगो। दुःखो अनरियो अनर्थसंहितो। एते ते भिक्खवे उभो अन्ते अनुपगम्य मज्जिमा पटिपदा। तथागतेन अभिसम्बुद्धा। चक्षुकर्णी ज्ञानकर्णी उपसमाय अभिज्ञाय सम्बोधाय निब्बानाय संवत्ति। कतमाच सा भिक्खवे मज्जिमा पटिपदा। तथागतेन अभिसम्बुद्धा। चक्षुकर्णी ज्ञानकर्णी उपसमाय अभिज्ञाय सम्बोधाय निब्बानाय संवत्ति। अयमेव अरियो अट्टाङ्गिको मग्गो सीयतीदं सम्मादिट्ठि
Samma Sankappo Samma Vaca Samma Kammanto Samma Ajivo Samma Vayamo Samma Sati Samma Samadhi Ayanko sabhikkave Majjhima Patipada Tathagatena Abhisambuddha Chakku Karani Jnana Karani Upasamaya Abhinyaya Sambodhaya Nibbanaya Sanvattati Idam kopana bhikkhave dukkhaṃ ariya sacchaṃ jātipi dukkha jarapi dukkha Vyadipi dukkho Maranampi dukkham Appiyehi sampayogo dukkho Piyehi vipayogo dukkho Yang piccang na labhati tampi dukkhaṃ saṅkittena panchupadānakkhandhā dukkha idam kopana bhikkhave dukkha samudayam ariya saccam yayam tanha Puno bhavika Nandiraga sahagata
यत्र तत्राभिनन्दिनी सीयतीदं कामतन्हा भवतन्हा विभवतन्हा इदं कोपन भिक्खवे दुःख निरोधं अरिय सत्यं यो तस्सायेव तन्हाय अशेष विराग निरोधो जागो पटिनिस्सको मुक्ति अनालयो इदं कोपन भिक्खवे दुःख निरोधगामिनी पटिपदा हरिय सत्यं अयमेव अरियो अट्ठङ्गिको मग्गो सेयतीदं सम्मादिट्ठी सम्मा संकप्पो सम्मा वाचा सम्मा कम्मन्तो सम्मा आजीवो सम्मा वायामो सम्मा सति सम्मा समाधि इदं दुःखं हरिय सच्चन्ति मे भिक्खवे पुंबे अननुसुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि तंकोपनिदं दुःखं अरिय सत्यं परिज्ञेयन्ति मे भिक्खवे पुंबे
අනනුස්සුතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි තංකෝපනිදං දුක්ඛං අරිය සත්‍යං පරිඤ්ඤාතන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි ඉදං දුක්ඛ සමුදයං අරිය සත්‍යන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි පනිදං දුක්ඛ සමුදයං අරිය සත්‍යං පහතබ්බන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි තංකෝපනිදං දුක්ඛ සමුදයං අරිය සත්‍යං පහීනන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු
චක්කුම් උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි ඉදං දුක්ඛ නිරෝධං අරිය සච්ඡන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුම් උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විජ්ජා උදපාදි ආලෝකෝ උදපාදි තංකෝපනිදං දුක්ඛ නිරෝධං ආරිය සත්‍යං සච්චිකාතබ්බන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුම් උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි තංකෝපනිදං දුක්ඛ නිරෝධං ආරිය සත්‍යං සච්චිකතන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුම් උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි ඉදං දුක්ඛ නිරෝධ ගාමිනී පටිපදා ආරිය සච්ඡන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුම් උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විජ්ජා උදපාදි ආලෝකෝ උදපාදි
पनिदं दुःख निरोधगामिनी पटिपदा अरिय सच्चं भावे तब्बन्ति मे भिक्खवे पुंबे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विचा उदपादि आलोको उदपादि तंकोपनिदं दुःख निरोधगामिनी पटिपदा अरिय सच्चं भावितन्ति मे भिक्खवे पुंबे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विचा उदपादि आलोको उदपादि यावकीवञ्च मे भिक्खवे इमेषु चतुषु आर्यसत्येषु एवन्ति परिवर्तं द्वादशाकारं यथा भूतं ज्ञानदर्शनं न सुविशुद्धं अहोसि नेवतावाहं भिक्खवे सदेवके लोके समारके सब्रह्मके सत्समनः ब्राह्मणिया पजाय सदेव मनुष्याय अनुत्तरं सम्मा सम्बोधिं अभिसम्बुद्धो पच्चन्यासिं यतो चखो मे भिक्खवे इमेषु चतुषु आर्यसत्येषु एवन्ति परिवर्तं द्वादशाकारं यथा भूतं ज्ञानदर्शनं सुविशुद्धं अहोसि
सदेव के लोके समारके सब्रह्म के सत्समनः ब्राह्मणिया पजाय सदेव मनुष्याय अनुत्तरं सम्मा संबोधिं अभिसंबुद्धो पच्चन्यासिं ज्ञानञ्च पनमेदसनम् उदपादि अकुप्पामे चेतो विमुक्ति अयमन्तिमा जाति नत्तिदानी पुनर्भवोति इदमवोच भगवान् आत्मना पञ्चवक्या भिक्खु भगवतो भासितं अभिनन्दन्ति इमस्मिञ्च पनवैयाकरणस्मिन् भञ्जमाने आयस्मतो कुण्डन्यस्य विरजं वेतमलं धम्मचक्कुम् उदपादि यं किञ्चित् समुदयधम्मं सब्बं तं निरोधधम्मन्ति भवत्तिते च पन भगवता धम्मचक्रे भूमादेवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् भूमानं देवानं सद्दं सुत्वा चातुं महाराजिका देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा
देवेन वा मानेन वा ब्रह्मणा वा केनचिवा लोकस्मिन् चातुं महाराजिकानं देवानं सद्दं सुत्वा तावतिं सा देवा सद् मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् तावतिं सानं देवानं सद्दं सुत्वा यामा देवा सद्मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् यामानं देवानं सद्दं सुत्वा तुसिता देवा सद्मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् तुसितानं देवानं सद्दं सुत्वा निम्मानरति देवा सद् मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् निम्मानरतीनं देवानं सद्दं सुत्वा परनिम्मितवसवत्तिनो देवा सद्मनुस्सावेसुम्
एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ते परनिम्मितवसवत्तेनं देवानं सद्दं श्रुत्वा ब्रह्मपारे सज्जा देवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ते ब्रह्मपारे सज्जानं देवानं सद्दं श्रुत्वा ब्रह्मपुरोहिता देवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ते ब्रह्मपुरोहितानं देवानं सद्दं श्रुत्वा महाब्रह्मा देवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ते महाब्रह्मानं देवानं सद्दं श्रुत्वा परित्ताभा देवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ते परित्ताभानं देवानां
देवानां सद्दं सुत्वा अपमानबादेवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अपमानभानं देवानां सद्दं सुत्वा आभस्सरा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् आभस्सराणं देवानां सद्दं सुत्वा परित्यशुभा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् परित्यशुभानं देवानां सद्दं सुत्वा अपमानशुभा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अपमानशुभानं देवानां सद्दं सुत्वा शुभखिन्नका देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा
लोकस्मिन् ते सुबकिन्हकानां देवानां सद्दं सुत्वा वेहप्पला देवा सद्दमनुसावे एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ते वेहप्पलानां देवानां सद्दं सुत्वा अविहा देवा सद्दमनुसावे एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ते अविहानं देवानं सद्दं सुत्वा अतप्पा देवा सद्दमनुसावे एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ते अतप्पानं देवानं सद्दं सुत्वा सुदस्सा देवा सद्दमनुसावे एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ते सुदस्सानं देवानं सद्दं सुत्वा सुदस्सी देवा सद्दमनुसावे एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा
ब्रह्मणा वा केन चैवा लोकस्मिन् ते सुदस्सेनं देवानं सद्दं सुत्वा अकनिष्ठका देवा सद्दमनुसा वेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केन चैवा लोकस्मिन् ते इतिहतेन खनेन तेन मुहूर्तेन याव ब्रह्मलोका सद्दो अभुगज्जे अयञ्च दशसहस्री लोकधातु संकम्पे संपकम्पे संपवेदे अपमानोच उलारो ओभासो लोके पातुर्होसि अतिकम्म देवानं देवानुभावन्ति अतको भगवा उदानं उदानेसि अन्यासेवत भो कुण्डन्यो अन्यासेवत भो कुण्डन्यो ते इति हिदं आयस्मतो कुण्डन्यस्य अन्या कुण्डन्यो त्वेव नाम अहोसि